उलुकलं विकृष्टो दामनाबद्धं च बालकं कस्य आश्चर्यवद्वादमिति कातराः बाला ऊचुरलीनितिः त्रिदामूलुकलम्। विगर्गस्तामध्यकेनः पुरुषां वावचक्ष्मे नातिताजं विग्रहो घटदीति तस्यताः बालस्य तत्पाठनमगर्भोः विचरसन्निमर्जीतसाः उलूकलं विकृष्टो दामनाबद्धं समाद्वदः विवेकानन्दवृषः वदनं विमुमोचः गोपे सम्भवनृत्याः भगवन्बालविदा क्वचितः उदगयाद क्वचन मुग्धस् तत्वशोदारयन्त्रवात् बिभ्रति क्वचित् कवितां बिटुकोनमानवादुकम् भाज्यमयकृतः सोनं च मृतमावानदसिताचरं लोका आत्मनमृत्यवश्यताम् मृतस्य वाह वैहर्कां भगवान् बालचेष्टितैः ज्ञानाभुवो फलानि श्रुत्वा सत्वरानमुच्चिताः फलार्थे धन्यमादाय यो सर्वफलप्रदाः फलविक्रयणे तस्याः जितधान्यं घृतवहां फलैरा फलिते ततने फलभण्डामपूरि च हरितर्गीतमकृष्टो भगनदानपदाय रामं चोरोहिणीं देवीं निरन्तम बालगर्भसम्मानोपेयादं यदा होतोः क्रीडासङ्गेन पुत्रकोः यशदा प्रेमयामास रोहिणीं पुत्रवत्सलां क्रीडन्तं सा सुता बाले रतिवेलं सा गजाः यशोदा जोहवितकृष्णाः तदर्शेनास्तं दरस्तने कृष्ण कृष्णारविन्दाख्या तात एषनं विवाह।